हरि ओम् नमः सर्वेभ्यः। अद्य व्याकरणशास्त्रप्रवेशकक्षायाः 25तमं दिनं वयं वृद्धिसन्धिं पठिष्यामः। तत्र वृद्धिसन्धि पठने तत्र सूत्रत्रयं वर्तते। वृद्धिरेचि एत् एधत् यूत्स् उपसर्गात् धृति धातो। एतानि त्रीणि सूत्राणि अपि वृद्धिसंज्ञाविधायकं वृद्धिविधायकं सूत्राणि। तत्र इदानीं वयं सप्तसूत्राणि वयं स्वीकुर्मः। अत्र वृद्धिरेचि उपसर्गात् धृति धातो एतत् सूत्रद्वयं स्वीकुर्मः। ततः परं तत्र उपसूत्राणि पञ्चसूत्राणि भवन्ति। वृद्धिराधैच् उपसर्गाः क्रियायोगे भ्वादयः धातवः चादयो असत्वे प्रादयः। एतानि पञ्चसूत्राणि उपसूत्राणि भवन्ति। मुख्यविधिसूत्राणि तत्र पश्यामः चेत् तत्र सूत्रद्वयमेव भवति। वृद्धिरेचि उपसर्गात् धृति धातो। पुनः तत्र एत् एधत् यूत्स् इत्येतदपि वृद्धिविधायकं सूत्रमेव, परन्तु तत्तु अत्र एङि पररूपम् इत्यनेन सह वयं पठिष्यामः। परन्तु त्रीणि वृद्धिविधायकं सूत्राणि सन्ति, परन्तु इदानीं वयं सूत्रद्वयं स्वीकृत्य पठामः। पुनः अग्रिमप्रकरणे वयं एत् एधत् यूत्स् इत्यस्य अपि पठनं करिष्यामः। So there are 7 sutras we will study together, and the middle sutra will study along with the next set. अस्तु, इदानीम् अग्रे चरामः। तत्र वृद्धिरेचि इति वृद्धिविधायकं सूत्रं, यथा आद्गुणः इत्येतत् गुणविधायकं सूत्रं भवति, तद्वत् एव वृद्धिरेचि इत्यपि इत्येतत् वृद्धिविधायकं सूत्रं भवति। तत्र वृद्धिः प्रथमा एकवचनान्तं रूपम्, एचि इति सप्तमी एकवचनान्तं रूपं, पुनः आद्गुणः इत्यस्य अनुवृत्तिः तत्र भवति। ततः आत् इत्येतत् पदं तत्र अनुवर्तते। पुनः अत्र संहितायां तथा एकः पूर्वपरयोः अनयोः तत्र व्याप्तिः अत्रापि भवति। यथा आद्गुणः इत्यत्र संहितायां ततः एकः पूर्वपरयोः इमो अधिकारो तत्र आस्तां, तद्वत् एव अत्रापि इमो अधिकारः भवतः। अत्र एतत् सूत्रं विधिसूत्रं भवति। अत्र पूर्णसूत्रम् आत् अचि पूर्वपरयोः एकः अत्र वृद्धिः भवति। अत्र आद् एचि पूर्वपरयोः एकः वृद्धिः इति स्वीकरणीयम्। अत्र जस्ट कॉपीड फ्रॉम द प्रीवियस वन, सो आई एम सॉरी अबाउट दैट। सो आत् एचि पूर्वपरयोः एकः वृद्धिः। सो इदानीम् अवगन्तुं शक्नुमः इति चिन्तयामि। अत्र एचि इति प्रत्याहारः। अत्र ए ऐ ओ औ अत्र चत्वारः वर्णाः गृह्यन्ते। ए ओ ऐ औच् इत्यनयोः माहेश्वरसूत्रयोः ए ऐ ओ औ एते वर्णाः गृह्यन्ते। तथा वृद्धिः इति संज्ञा। अत्र वृद्धिः एच्, अत्र वृद्धिः इति संज्ञा। परन्तु इदानीं वृद्धिसंज्ञां वयं न अधीतवन्तः। तत्र पुनः संज्ञासूत्रमेकम् अस्ति, तत् पठित्वा अत्र पुनः आगच्छामः। तत् संज्ञासूत्रं वृद्धिराधैच् इति सूत्रं। तेन सूत्रेण वृद्धिसंज्ञा विधीयते। सा एव संज्ञा अत्र अस्मिन् सूत्रे प्रयुक्ता वर्तते। इदानीम् एकवारं वृद्धिराधैच् पठित्वा वृद्धिरेचिम् आगच्छामः। अत्र वृद्धिराधैच्, अत्र वृद्धिः प्रथमा एकवचनान्तं रूपम्, आत् एच् प्रथमा एकवचनान्तं रूपम्। अत्र अनुवृत्तिः वा अधिकारः वा नास्ति, तथा सूत्रप्रकारः संज्ञासूत्रमिदम्। अत्र अनुवृत्तिसहितम् आत् एच् वृद्धिः। कः अर्थः? आत् इत्यनेन आकारः एव गृह्यते, दीर्घः आकारः एव तत्र गृह्यते। पुनः एच् इत्यत्र एतत् प्रत्याहारः, क्षम्यताम्, ऐच् इति प्रत्याहारः। तत्र ऐकारः औकारः उभयोः ग्रहणं तत्र भवति। अत्र ऐकारः दीर्घः एव ऐकारः तत्र गृह्यते, तथा दीर्घः एव औकारः तत्र गृह्यते। तत्र कथं तत्र दीर्घः एव ऐकारः दीर्घः एव औकारः इति चेत् तत्र तप्रकृत ऐच् वर्णः, अत्र ऐच् प्रत्याहारः तत्र वर्तते। अत्र तात्परः इति तत्पुरुषस्वीकारे तकारात् परम्
ऐच् इति वर्तते, अतः ऐच् इत्यनेन बोध्यमानाः वर्णाः तत्कालस्य एव ग्रहणं कुर्युः इति आशयः। अतः ऐकारः औकारः तत्र द्वयोः अपि दीर्घप्रभेदाः एव गृह्यन्ते, अतः ऐकारस्य षट् औकारस्य अपि षट्। पुनः अत्र आत् इत्यत्र तपरकर्णं कृतं वा न वा, अत्र आत् ऐच् इति एवं एतादृशमेव वयं विग्रहं दर्शयामः, परन्तु आत् इत्यत्र तपरकर्णं न कृतम्, अत्र केवल आकारः एव अस्ति, अतः आकारः तैच् इत्येवं वक्तव्यम् आसीत्, परन्तु आतैच् इत्येव तत्र विभागः कृतः, तथा एव अस्माभिः अपि पठ्यते। अतः आत् इत्यत्र तपरकर्णं न कृतम्, अत्र आकारः केवल आकारः तत् दीर्घः एव आकारः तत्र गृह्यते इति ज्ञातव्यम्। किमर्थं तत्र आकारस्य तपरकर्णं न भवति इति चेत् सर्वदा तपरस्तत्कालस्य इत्यनेन यः तपरः क्रियते सः तपरः सर्वदा माहेश्वरे सूत्रेषु विद्यमानानां वर्णानामेव तपरकर्णं भवति। इदानीं पश्यामः आ इ उन् इत्यत्र ह्रस्वः आकारः, ह्रस्वः इकारः, ह्रस्वः उकारः, एतेषामेव तपरकर्णं सिद्ध्यति, परन्तु तत् प्रभेदानां यथा दीर्घ आकारस्य वा दीर्घ ईकारस्य वा दीर्घ ऊकारस्य वा तपरकर्णं न भवति, कर्तुं न शक्नुमः। अतः आत् इत्यत्र आकारः वर्तते, आकारः माहेश्वरसूत्रे नास्ति, आ इ उन् इत्यत्र ह्रस्वः एव आकारः अस्ति, अतः ह्रस्वकारस्य एव तपरकर्णं साध्यम् इति कारणेन अत्र आत् इत्यत्र तपरकर्णं न स्वीक्रियते। पुनः अयं प्रश्नः भवेत्, किमर्थं माहेश्वरसूत्रेषु विद्यमानानामेव तपरकर्णं किमर्थं क्रियते, तत्र किं प्रमाणम् अथवा शास्त्रे किमपि उक्तमस्ति वा इति चेत् आम्, तत्र उक्तमस्ति। अत्र तपरस्तत्कालस्य इत्यत्र अनुदित् सवर्णस्य च प्रत्ययः इत्यस्मात् अन् इति पदम् अनुवर्तते। अत्र एकवारं अनुदित् सवर्णस्य च प्रत्ययम् एकवारं पश्यामः। तत्र अनुदित् सवर्णस्य च प्रत्ययः इत्यत्र अन्वर्णः अन्वर्णः तपरः भवितुम् अर्हति इति तपरस्तत्कालस्य इत्यनेन ज्ञायते। इदानीं कः अत्र अन्वर्णः कः भवति, अनुदित् सवर्णस्य च प्रत्ययः इत्यत्र अन्वर्णः कः भवितुम् अर्हति इति चेत् तत्र अनुदित् सवर्णस्य च प्रत्ययः इत्यत्र विद्यमानः अन्वर्णः सवर्णान् न गृह्णाति। So this is very crucial thing to remember. The an which is present in anudit savarnasya cha pratyaya will not do the savarna grahanam. It just does akaratah nakara paryantam it sanyakan vihaya ye varnaha madhye bhavanti madhyasthaha bhavanti teshameva grahanam an itinena bhavati, परन्तु तेषां प्रभेदानां ग्रहणं तत्र न भवति। अतः it is only special case where an in anudit savarnasya cha pratyaya, there the an doesn't do the savarna grahanam. So why it doesn't do the savarna grahanam? Now next question. Okay, now you understood, right? It does anudit savarnasya cha pratyaya ityatra vidyamanaha anvarnah savarna grahanam na karoti, ततः सः एव अन् शब्दः तपरस्तत्कालस्य इत्यत्र अपि अनुवर्तते इति कारणेन तपरः अपि अन्वर्णे परे एव भवति, परन्तु तत्र अन्वर्णः सवर्णग्रहणं न करोति इति कारणेन सवर्णानां तपरकर्णं न सिद्धं भवति। सो अनुदित् सवर्णस्य च प्रत्ययः there an doesn't do the savarnagrahanam, and the same an is actually carried forward for taparas tatkalasya. So the tapara can only happen to the anvarnas and which are not savarnas. So maybe if you are not able to recollect now, I mean if you are not able to understand it now, maybe you can listen to it again. अत्र किं ज्ञातव्यम्, अनुदित् सवर्णस्य च प्रत्ययः इत्यत्र विद्यमानः अन्वर्णः अन् प्रत्याहारः सवर्णान् न गृह्णाति. So now the next question, why it doesn't do the savarna grahanam? So savarna grahanam केन सूत्रेण विधीयते, अनुदित् सवर्णस्य च प्रत्ययः इत्यनेन सूत्रेण savarna grahanam भवति। तस्मिन् एव सूत्रे विद्यमानः अन्वर्णः कथं सवर्णग्रहणं कुर्यात्,
So we are going to study Savarna Grahanam by Anudit Savarnasya Cha Pratyaya. So only after completing the study of Anudit Savarnasya Cha Pratyaya, then only the Savarna Grahanam we will understand how the Savarna Grahanam happens. So that means while studying Anudit Savarnasya Cha Pratyaya, we don't know what is Savarna Grahanam. So in that case, the an which is present in the Savarna Grahaka Sutram does not do the Grahanam of other Savarnas. Because only after studying the Sutram we will know what is Savarna Grahanam. But in the Sutram any such Pratyahara is used, then definitely that we cannot do Savarna Grahanam for that Pratyahara because that is yet to be studied. So hope you are able to get it. So in that case the an ityatra Savarna Grahanam na bhavati. Astu. So this is all little Shastrik Vishyas, but all we need to take is Anudit Savarnasya Cha Pratyahara ityatra vidyamanaha anvarnaha an iti pratyaharaha savarnan na grihnati prathamam. Dvitiyam taparastatkalasya ityatra an iti anuvartate atra an iti savarnan na grihnati iti karanena taparakaranamapi savarna varnanam taparakaranam naiva bhavati. Dvitiyam अतः सर्वदा तपरकरणं माहेश्वरसूत्रेषु विद्यमानानां वर्णानामेव भवति. अतः आत् इत्यत्र आकारः माहेश्वरसूत्रेषु नास्ति. अतः अत्र तपरकरणं नाङ्गीक्रियते. अतः केवल आकारः प्लस् ऐकारः औकारः एतेषाम् एव वृद्धिसंज्ञा भवति. So if you are not able to understand all these logics, all you need to understand is these three letters, they get the name called vriddhi. Akara, aikara and aukara. अस्तु इदानीं वृद्धिरेचि. अत्र वृद्धिरेचि इत्यत्र वृद्धिः भवति इति ज्ञातं. तत्र वृद्धिरादेच् इत्यनेन आकारस्य ऐकारस्य औकारस्य वृद्धिसंज्ञा भवति. अतः पूर्णसूत्रस्य अर्थः कः भवति इति चेत् अत्र पूर्वनिमित्तं कः अस्ति. अत्र तस्मात् इति उत्तरस्य इत्यनेन पञ्चमनिर्दिष्टेन शब्देन पूर्वनिमित्तं बोध्यते. अतः आत् इति पञ्चमी शब्दः. अतः एतत् पूर्वनिमित्तं भवति. तेन अवर्णः इति ज्ञायते. अकारः वा आकारः वा. अत्र यद्यपि प्लुताकारः अपि गृह्यते, तत्र प्लुताकारस्य विधानम् अत्र प्लुताकारस्य साध्यता न भवति. अतः ह्रस्वकारः दीर्घाकारः एव अत्र भवति. सो इन् बोत् गुणसन्धि and वृद्धि सन्धि, the plutakara, though it is ath which captures plutakara also, but we never have any application of plutakara for this sutra. Astu agre paranimittam kim bhavati. Atra saptami nirdeshena paranimittam bodhyate. Atra ech iti paranimittam. अत्र एकारः ऐकारः ओकारः औकारः चत्वारः वर्णाः भवन्ति. अनयोः संहिता यत्र भवति तत्र आदेशः वृद्धिः भवितुम् अर्हति. अत्र वृद्धिः इत्युक्ते आकारः ऐकारः औकारः. इदानीं वृद्धिः कुत्र भवति इति चेत् एकः पूर्वपरयोः इत्यनेन उभयोः स्थाने वृद्धिः भवति. सो दिस् इस् ओवराल् अण्डर्स्टाण्डिङ्ग् आफ् दिस् सूत्रम्. यत्र यत्र अकारः वा आकारः वा प्लस् एच् वर्णः यत्र यत्र भवति उभयोः स्थाने वृद्धिः भवति इति अस्य सूत्रस्य अर्थः. इदानीं साक्षात् उदाहरणानि वयं पश्यामः. तत्र कृष्ण प्लस् एकत्वम्. अत्र अकारः एकारः. अत्र अकारः आत् तत्र गृह्यते, अवर्णः अस्ति. एकारः एच् वर्णः. अत्र अनयोः स्थाने ऐकारादेशः भवति. कथम् ऐकारादेशः इति चेत् पुनः तत्र स्थाने अन्तरतमः इत्यनेन एकारस्य सदृशतमः एकारेण सदृशतमः वर्णः ऐकारः तत्र आदेशः भवति. अतः कृष्णैकत्वम् इति रूपसिद्धिः. तद्वतेव गङ्गा प्लस् ओघः इत्यत्रापि आकार ओकारयोः संहितायाम् औकारादेशे कृते गङ्गौघः इति रूपसिद्धिः भवति. एतत् स्पष्टं. तद्वतेव अन्यानि उदाहरणानि अपि वयम् एकवारं पश्यामः. So we have only 8 combinations we can get from this sutram. Akara and akara with
ekara, aikara, okara and avkara. The examples are Krishnaikatvam, Devaishwaryam, Jalaughaga, Krishnautkanthyam. So etani udaharanani akarasya udaharanani tadvativa akarasya Lalitaikatvam, Lalitaishwaryam, Ganghaugaha, Ganghauchityam. एतानि उदाहरणे आकारस्य भवन्ति. सो यत्र यत्र रक्तवर्णेन लिखितानि सन्ति तत्सर्वम् अस्माकं लघुसिद्धान्तकौमुद्याम् उदाहरणानि तानि उदाहरणानि लघुसिद्धान्तकौमुद्यां दृश्यन्ते. अन्यानि अस्माकं ज्ञानार्थं मया तत्र लिखितानि सन्ति. सो दिस् इस् आल् अबौट् द वृद्धि सन्ति. नमस्ते महोदय. नमस्ते. अत्र आत् एच् अस्ति खलु, सूत्रे वृद्धिरादैच् अत्र ऐच् शुद्ध्यते न? No, it's not. Vridhiradesh is a Sakya Sutra. Aich, correct. But there, instead of here, H is there. There, Aich. Aich, yes. But in the screen, just show me the screen. There, H only is written. Not H like. Where? In the screen. Top, Vruddhivi, At, H. But okay. Yeah, correct. This is Ataich, correct. This is correct. It should be right. Ataich. Yeah, thank you for reminding it. धन्यवादः. महोदय, भवान् उक्तवान् अनुदित् सवर्णस्य च प्रत्यय इत्यनेन अण्वर्णः सवर्णान् न ग्रह्णाति इति. आम्. किन्तु वयं पठितवन्तः अप्रत्ययः अण् सवर्णान् ग्रह्णाति इति. No. In अनुदित् सवर्णस्य च प्रत्ययः सः अण् शब्दः वर्तते खलु, सः शब्दः सः प्रत्याहार सवर्णान् न गृह्णाति. In that sutram only that अण् doesn't do the savarna grahana. Which अण्? अनुदित् सवर्णस्य च प्रत्ययः. There the first word itself is अण्, right? अण्. Yeah, that अण् doesn't do the savarna grahana. Then how does it become a savarna grahakam sutra? That's what it tells you. All the an letters will get the savarna. It does the savarna grahanam. It does. That's what the sutram says. But an, which is there in the sutram itself, doesn't do the savarna grahanam. That's because the sutram is going to say what is savarna grahanam. Only after studying the sutram you will know what is savarna grahanam. So to understand the sutram, you need to understand what is an. So by the time you read an in the sutram, you don't know anything about savarna grahanam. So in that case, the an which is in the sutram doesn't do savarna grahanam. So after only studying the sutram, we come to know. Yeah, after studying sutram, we know all the pratyaharas which are part of an, they do the savarna grahanam. But while studying the sutram, if there is an shabda in the sutram, right? Then at the point of studying, you will not know what is savarna grahanam. So you don't do the savarna grahanam for an. Is that clear? Or? It's okay. It's clear now. Yeah, I see a comment, it's getting more confused. But if you are getting confused, don't get into all these things. All we need to know what are letters are Vriddhi letters and how to apply that Vriddhi Adesha using this Vriddhi Rechi Sutra. If you are able to get that part, like how Krishnaikatvam is derived, then we are good for this level. Astu, dhanyavadaha. Vayam agrimakakshayam melishyamah.